हेतुप्राप्तेन्द्रियागस्व कार्ययोगस्वबोधकः शीलरूपकृताशेष रसभोगसुखावहः लीलागोवर्धनोद्धार पालितस्व व्रजप्रियः गोपस्वच्छन्दलीलार्थ गर्गवाक्यार्थबोधकः इन्द्रधेनुस्तुते प्राप्त गोविन्देन्द्राभिधानवान् व्रतादिधर्मसंसक्त नन्दक्लेशविनाशकः नन्दादिगोपमात्रेष्ट वैकुण्ठगतिकारकः वेणुवादस्मरक्षोभ मत्तगोपीविमुक्तिदः सर्वभावप्राप्तगोपी सुखसंवर्धनक्षमः गोपीगर्वप्रणाशार्थ तिरोधानसुखप्रदः कृष्णभावव्याप्तविश्व गोपीभावितवेषधृक् राधाविशेषसंभोग प्राप्तदोषनिवारकः परमप्रीतिसङ्गीत सर्वाद्भुतमहागुणः मानापनोदनाक्रन्द गोपीदृष्टिमहोत्सवः गोपिकाव्यक्तसर्वाङ्गः स्त्रीसम्भाषाविशारदः रासोत्सवमहासौख्य गोपीसंभोगसागरः जलस्थलरतिव्याप्त गोपीदृष्ट्यभिभूजितः शास्त्रानपेक्षकामेक मुक्तिद्वारविवर्धनः सोदर्शनमहासर्वग्रस्तनन्दविमोचकः गीतमोहितगोपीदृक्शङ्खचूडविनाशकः गुणसङ्गीतसन्तुष्टिर्गोपीसंसारविस्मृतिः अरिष्टमथनोदित्य बुद्धिव्यामोहकारकः केशिघाती नारदेष्टो व्योमासुरविनाशकः अक्रूरभक्तिसंरब्ध पादरेणुमहानिधिः रथावरोहशुद्धात्मा गोपीमानसहारकः हृदसन्दर्शिताशेष वैकुण्ठाक्रूरसंस्तुतः मथुरागमनोत्साहो मथुराभाग्यभाजनम् मथुरानगरी शोभा दर्शनोत्सुकमानसः दुष्टरञ्जकघाती च वायकार्चितविग्रहः वस्त्रमालासु शोभङ्ग कुब्जालेपनसुभूषितः।